think we will switch over to the mobile device directly. Your voice is echoing. Yeah, I just switch. Is this fine? Is the audio okay? Yes. Yes, Varsha. कोदण्डी कौशिकस्य क्रतुवरमवितुल्लक्ष्मणेनानुयातो यातो भूस्तात वाचा मुनिकथितमनुद्वन्द्वशान्ताद्वखेदः कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातो यातो भूस्तात वाचा मुनिकथितमनुद्वन्द्वशान्ताद्वखेदः कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातो यातो भूस्तात वाचा मुनिकथितमनुद्वन्द्वशान्ताद्वखेदः नृणान्त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम् नृणां त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम् नृणान्त्राणाय बाणैर्मुनिवचनबलात् ताटिकां पाटयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम् ताटकां, not tatikam. Okay, go for the full verse. कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातो यातो भूस्तात वाचा मुनिकथितमनुद्वन्द्वशान्ताद्वखेदः नृणां त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाठयित्वा लब्ध्वा Pata, not patha. It's a small, is it? Okay. नृणां त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वा स्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम् कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातो यातो भूस्तात वाचा मुनिकथितमनुद्वन्द्वशान्ताद्वखेदः नृणान्त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनगमो देवसिद्धाश्रमाख्यम् कोदण्डी कौशिकस्य क्रतुवरमवितुल्लक्ष्मणेनानुयातो यातो भूस्तात वाचा मुनिकथितमनुद्वन्द्वशान्ताद्वखेदः नृणान्त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम् राधा कृष्णन जी, बीना जी। मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन्
मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् Very good. मारीचन्द्राव्ययित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पथिपदरजसा प्राप्य वैदेहगेहम् कल्यां कुर्वन्न हल्याम् अधिपदरजसा प्राप्य वैदेहगेहम् कल्यां कुर्वन्नहल्यां पतिपदरजसा प्राप्य वैदेहगेहम् भिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा बिन्दानश्चान्द्रचूडन् बिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा भिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठथास्त्वं त्रिभिरपि च समं भ्रातृवैरैः सदारैः not वै वीरैः राज्यं प्रादिष्टथास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः राज्यं प्रातिष्ठतास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पतिपदरजसा प्राप्य वैदेहगेहम् मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्याम् अधिपदरजसा प्राप्य वैदेहगेहम् मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पथिपदरजसा प्राप्य वैदेहगेहम् भिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठथास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः भिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रादिष्टथास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः भिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठथास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्याम् पतिपदरजसा प्राप्य वैदेहगेहम् बिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रादिष्टथास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन्
कल्यां कुर्वन्नहल्यां पथिपदरजसा प्राप्य वैदेहगेहम् भिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठतास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पतिपदरजसा प्राप्य वैदेहगेहम् भिन्दानश्चान्द्रचूडन् धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठतास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः। सुमना जी, सुमिता जी। आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रमय्य स्वतेजो Tejaha, we are reading Tejo. Same like Jataha, we have read Jato. आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रमय्य स्वतेजः आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रम्य स्वतेजः ओके आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रम्य स्वतेजः संक्रम्य आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रम्य आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रम्य स्वतेजः संक्रमय्य याते यातोस्य योध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते याते यातोस्य योध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते याते यातोस्य योध्यां याते यातोस्य योध्यां सुखमिह निवसन् कान्त्या कान्तमूर्ते कान्तया कान्तमूर्ते कान्तया कान्तमूर्ते ट्यून शत्रुघ्नेनैकदाथ गतवति भरते मातुलस्याधिवासम् शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासम् शत्रुघ्नेनैकदाथो गतवती भरते मातुलस्याधिवासम् गतवती तीरस्व तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या तातारब्धो फोर्थ लाइन ट्यून एंडिंग ओके तातारब्धो भिषेकस्त्व किल विहतः केकयाधीशपुत्र्या. So it is first line tune you are using. You will slowly get that tune. Arundhane rushanthe
भृगुकुलतिलके संक्रमय्य स्वतेजो याते यातोऽस्य योध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते। आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रमय्य स्वतेजो याते यातोऽस्य योध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते। आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रमय स्वतेजो याते यातोऽस्य योध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते। Much better. Sankramayya yatosya, not yatosya. शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासं तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या। शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासं तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या। शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासं तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या। आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रमय्यत्स्वतेजो याते यातोऽस्य योध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते। शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासं तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या। आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रमय स्वतेजो याते यातोऽस्य योध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते। शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासं तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या। Very good. Very good. Only one mistake. Tava. Only. Not tav. Tava. Very good. Very good. आरुन्धाने रुषान्धे भृगुकुलतिलके संक्रमय्य स्वतेजो याते यातोऽस्य योध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते। शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासं तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या। लता कार्तिक जी, लता बालचंद्रन जी। तातोक्त्या यातु कामो वनमनुजवधू संयुतश्चापधारः। तातोक्त्या यातु कामो वनमनुजवधू संयुतश्चापधारः। तातोक्त्या यातु कामो वनमनुजवधू संयुतश्चापधारः। पौराणारुध्य मार्गे गृहनिलयगतस्त्वञ्जटाचीरधारी। पौराणारुध्य मार्गे गुहनिलयगतस्त्वञ्जटाचीरधारी। पौराणारुध्य मार्गे गुहनिलयगतस्त्वञ्जटाचीरधारी।
नावासन्तीर्य गङ्गामधिपदविपुनस्तं भरद्वाजमारात्. The ending. नावासन्तीर्य गङ्गामधिपदविपुनस्त्वं भरद्वाजमारात् नावासन्तीर्य गङ्गामधिपदविपुनस्तं भरद्वाजमारात् नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूटे गिरीन्द्रे. नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूटे गिरीन्द्रे नत्वा तद्वाक्यहेतोरतिसुखमवसिश्चित्रकूटे गिरीन्द्रे. तातोक्त्या यातु कामो वनमनुजवधू संयुतश्चापधारः पौरानारुध्य मार्गे गुहनिलयगतस्त्वञ्जटाचीरधारी. लता जी, लता कार्तिक जी. sorry तातोक्त्या यातु कामो वनमनुजवधू संयुतश्चापधारः पौरानारुध्य मार्गे गुहनिलयगतस्त्वञ्जटाचीरधारी. तातोक्त्या यातु कामो वनमनुजवधू संयुतश्चापधारः पौरानारुध्य मार्गे गुहनिलयगतस्त्वञ्जटाचीरधारी. नावासन्तीर्य गङ्गामधिपदविपुनस्तं भरद्वाजमारान्नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूटे गिरीन्द्रे. भरद्वाजमारान्नत्वा, because tam Bharadwaja natva. Tam, he bowed down to Bharadwaja Rishi. Natva, having bowed down to Bharadwaja Rishi. So natva is for Bharadwaja. And Bharadwaja Maharat. Arat is nearby. Nearby Bharadwaja. To Bharadwaja. Natva of the fourth line is to Bharadwaja Maharat. So Bharadwaja Maharan natva should come together. नावासन्तीर्य गङ्गामधिपदविपुनस्त्वं भरद्वाजमारान्नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूटे गिरीन्द्रे. Tam Bharadwaja and not Tvam. Tam. नावासन्तीर्य गङ्गामधिपदविपुनस्तं भरद्वाजमारान्नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूटे गिरीन्द्रे. तातोक्त्या यातु कामो वनमनुजवधू संयुतश्चापधारः पौरानारुध्य मार्गे गुहनिलयगतस्त्वञ्जटाचीरधारी. नावासन्तीर्य गङ्गामधिपदविपुनस्त्वं भरद्वाजमारान्नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूटे गिरीन्द्रे. तातोक्त्या यातु कामो वनमनुजवधू संयुतश्चापधारः पौरानारुध्य मार्गे गुहनिलयगतस्त्वञ्जटाचीरधारी. नावासन्तीर्य गङ्गामधिपदविपुनस्तं भरद्वाजमारात् नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूटे गिरीन्द्रे. Vasashchitrakuटे. तश्चित्र Ta avasaha.
lived happily. तातोऽप्यायातु कामो वनमनुजवधू संयुतश्चापधारः पौरानारुध्य मार्गे गुहनिलयगतस्त्वञ्जटाचीरधारी नावासन्तीर्य गङ्गामधिपदविपुनस्तं भरद्वाजमारां नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूटे गिरीन्द्रे. Continue. श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातम्. श्रुत्वा पुत्रातिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातम्. श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातम्. तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुकां मेदिनीं च. तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुका मेदिनी च. तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुकां मेदिनी. No, where did I go wrong now? तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुकां मेदिनीं च. अत्रिन्नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायम्. अत्रेन्नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायम्. अत्रिन्नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायम्. हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोषारभङ्गी. हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोश्चा. हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोश्चारभङ्गी. हत्वा दैत्यं विराधं हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभो कलय सुगतिमकलय. ओके. हत्वा दैत्यविराधं सुगतिमकलयश्चारुभोषारभङ्गी. Good. श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातम्. तप्तो दत्त्वाम्बुतस्मै निदधित भरते पादुकां मेदिनीं च. श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् श्रुत्वा पुत्रातिखिन्नं खलु भरतमुखात् श्रुत्वा पुत्रातिखिन्नं खलु भरतमुखात् स्वर्गयात्वं स्वर्गयातौ, not यात्वं, यातौ. Okay. श्रुत्वा पुत्रातिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातम्. तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुका मेदिनीं च. श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातम्. तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुकां मेदिनीं च.
अत्रिन्नत्वाथ गत्वा वनमति विपुलं दण्डकं चण्डकायम् हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभो शारभङ्गी अत्रेन्नत्वाथ गत्वा वनमति विपुलं दण्डकं चण्डकायम् हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोश्चारभङ्गी अत्रिन्नत्वाथ गत्वा वनमति विपुलं दण्डकं चण्डकायम् हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोषारभङ्गी श्रुत्वा पुत्रातिखिन्नं खलु भरतमुखात् स्वर्गयातं स्त्वतातं तप्तो दत्वाम्बुतस्मै निदधिथ भरते पादुका मेदिनीं च अत्रेन्नत्वाथ गत्वा वनमति विपुलं दण्डकं चण्डकायम् हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोषारभङ्गी Very nice. श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं तप्तो दत्वाम्बुतस्मै निदधिथ भरते पादुकां मेदिनीं च अत्रिन्नत्वाथ गत्वा वनमति विपुलं दण्डकं चण्डकायम् हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोषारभङ्गी. Very good. So it's tough, verse is tough, meter is tough, and then Bhattatiriji's language is tough. The yatis and the gamakas in that, and those repetitions and the construction, and then all top of that, as if it was not enough, our Anuswara rules also come in the picture. So, it's a very nice mouth clearing exercise when we do Narayanyam. Shritva putrartikhinnam khalu bharatamukhat swargayatam swatatam tapto dattvaambutasmai nidabhita bharate paduka medini cha अत्रिन्नत्वाथ गत्वा वनमति विपुलं दण्डकं चण्डकायम् हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोषारभङ्गी. राधा कृष्णन जी, सहाना जी. नत्वागस्त्यं समस्ता शरनिकरसपत्राकृतिं तापसेभ्यः नत्वागस्त्यं समस्ता शरनिकरसवक्त्राकृतिं तापसेभ्यः नत्वागस्त्यं समस्ता शरनिकरसपत्राकृतिं तापसेभ्यः प्रत्यश्रौषि. So pratyash, that tyash will also have a dvitva. Pratyashraushi priyaishi tadanucha munina Vaishnave divya chape. प्रत्यश्रौषि is F. Yes, F also and dirgha. So pratyashraushi Shri, like that. She, you have to pull she and then say the four also. Pratyashraushi, priyaishi. Both she's are long, and that shra also should be murdhani, dirgha and visarga. So fantastic exercise over there at the mouth. प्रत्यश्रौषि प्रियैषि वदनुजा मुनिना वैष्णवे दिव्यचापे. Very good. प्रत्यश्रेषि प्रियैषि Shrau. प्रत्यश्रौषि प्रियैषि तदनुच मुनिना वैष्णवे दिव्यचापे. Fakara.
श्रौषीः श्रौ प्रत्यय श्रौषी प्रियैषी श्रौषीः श्रौषीः प्रियैषी प्रत्यश्रौषी प्रियैषी तदनु च मुनिना वैष्णवे दिव्य चापे करेक्ट ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदौ वीक्ष्य भूयो जटायुम् ब्रह्मास्त्रे चाभिदत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुम् ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुम् मोदात् गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या मोदात् गोदात् अटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या Harshaji, is it Goda or is it Geda? Because here it is Geda here. गोदा Modat Geda Tatane. मोदात् गोदातटान्ते गोदावरी गोदा and Goda's Tatante, bank of that Godavari. Modat Goda Tatante Pariramasi Pura Panchavatyam Vadhutyam. It's 5 minutes beyond our time. 35th is ambitious, 34th we should complete, though it is late. I know we all want to watch the live over there, but we will complete. We are reading Ramayana only. Now what one by one he has achieved in the forest, and now how he is destructing all the Rakshasas, and how the Brahmastra is given by Agastya. Then like that, he's going on, and now they have come to Godavari in Panchavati. So the Ramayana is happening. We'll complete the 3 verses and then only we should stop. But we'll not do the 31st. I'll not. सपत्राकृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्य चापे नत्वागस्त्यं समस्ता शरनिगर सपत्राकृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषी तदनु न मुनिना वैष्णवे दिव्य चापे नत्वाग्यस्त्यं समस्ता शरनिकरसपत्राकृतिं तापसेभ्यः प्रत्यश्रोषी प्रियैषी प्रत्यश्रौषी प्रियैषी तदनु च मुनिना वैष्णवे दिव्य चापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदौ वीक्ष्य भूयो जटायुम् मोदात् गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या ब्रह्मास्त्रे चाभिदत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुम् मोदात् गोदात्तटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुम् मोदात् गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्याम् नत्वागस्त्यं समस्ता शरनिकरसपत्राकृतिं तापसेभ्यः प्रत्यश्रौषी प्रियैषी तदनु च मुनिना वैष्णवे दिव्य चापे ब्रह्मास्त्रे चाभिदत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुम् मोदात् गोदात्तटान्ते
परिरमसि पुरा पञ्चवट्यां वधूढ्या नत्वागस्त्यं समस्ताशरनिकरसपत्राकृतिं तापसेभ्यः प्रत्यैश्रोषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुं मोदात् गोदातटान्ते परिरमसि पुरा पंचवट्यां वधूट्याम्. Very good. नत्वागस्त्यं समस्ताशरनिकरसपत्राकृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुं मोदात् गोदातटान्ते परिरमसि पुरा पंचवट्यां वधूट्या. ललिता राजवडेजी, पुष्पाजी. प्राप्ताया शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा प्रात्याया शूर्पणख्या मदनचलधृतेरर्थनैर्निस्समः प्रात्याया शूर्पणख्या मदनचलधृतेरर्थनैर्निस्समहात्मा प्राप्ताया शूर्पणख्या मदनजलघृतेरर्थनैर्निस्सहात्मा मदनचलधृतेरर्थनैर्निस्सहात्मा. Shall I say once again? Yeah. प्राप्ताया शूर्पणख्या मदनचलघृतेरर्थनैर्निस्सहात्मा. Good. तां सौमित्रौ विसृज्य तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासां धृत्वा विसृज्य प्रबलतमरुषा. तां सौमित्रो विसृज्य प्रबलतमरुषा तेन निर्लूननासाम्. Very good. तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासाम्. दृष्ट्वैनां हृष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम्. दृष्ट्वैनानृष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम्. दृष्ट्वैनारुष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम्. व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणा दक्षतोष्मा. व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणा दक्षतोष्मा. Wow. व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणा दक्षतोष्मा. व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणा दक्षतोष्मा. Akshatoshma. Akshatoshma. Then before that is kshanat. That kshanat, tat kshanat. Tat kshanat, akshatoshma. Then before that, samadhikan. So samadhikan. And then what is samadhikan? Ayuta samadhikan. Ayuta, we have that, no? Yuta, ayuta.
1,000, 10,000, 100,000. So that ayuta samadhika. Ayuta samadhika. Then before that is what? Api. Before that is what? Vyahimsihi asharan. So vyahimsihi asharan api ayuta samadhikan tat kshanat akshatoshma. Oh my God. Okay. Praptaya shurpanakya madana jaladhriteirarthanairnissahatma saumitrau visrajya prabalatamurusha. Not chant when I am chanting. Then it is a disturbance, others cannot hear. Please don't chant with me. Praptaya shurpanakya madana jaladhriteirarthanairnissahatma तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासा. प्राप्ताया शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासाम्. प्राप्ताया शूर्पणख्या मदनचलघृतेरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासाम्. दृष्ट्वैनां हृष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम् व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणादक्षतोष्मा. दृष्ट्वैनावृष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम् व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणा दक्षतोष्मा. दृष्ट्वैनां हृष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम् व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणा दक्षतोष्मा. प्राप्ताया शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा तां सौमित्रो विसृज्य प्रबलतरुक्तमरुषा तेन निर्लूननासाम्. दृष्ट्वैनावृष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम् व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणा दक्षतोष्मा. प्राप्ताया शूर्पणख्या मदनचलघृतेरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्मूलनासाम्. दृष्ट्वैनां हृष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम् व्याहिंसीराशरनप्ययुतसमधिकांस्तत्क्षणा दक्षतोष्मा. प्राप्ताया शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासा. दृष्ट्वैनावृष्टचित्तं हरमभिपतितं दूषणं च त्रिमूर्धम् व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणा दक्षतोष्मा. Okay, very nice exercise. Now whom we have? Sumita Bhatisha ji, Lata Karthik ji.
सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीच माया सारंगम. Okay, Maya Sarangam. Over there we come and stop. सोदर्या प्रोक्तवार्ता विवसदशमुखादिष्टमारीच माया. Maya Sarangam. Okay. सोदर्या प्रोक्तवार्ता विवसदशमुख दिष्टमारीच माया सारंगम. सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीच माया सारंगम्. सारसाक्षात् स्पृहितमनुगतः प्रावधीर्बाणघातम्. सारसाक्षा सपृहितमनुगतः प्रावधीर्वाणघातम्. सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम्. Very good. तन्माया क्रन्दनिर्यापित भवदनुजां रावणस्था महर्षि. Half of the next line, Maharshi. Ravanastha Maharshi. तन्माया क्रन्दनिर्यापित भवदनुजां रावणस्था महर्षि. तन्माया क्रन्दनिर्यापित भवदनुजां रावणस्ता महर्षीत्. So half the has gone, then the balance. Tenarto pitva. There is a dvitva. Tenarto pitva kimapi mudamadhas tadvadhopayalabhat. Mudamadhas. Okay. तेनार्तोऽपित्ववन्तः किमपि मुद्मधास्त्वद्वधोपायलाभात्. Tune. You will slowly get. तेनातोऽपित्वमन्तः किमपि मधुमधास्त्वद्वधोपायलाभात्. Good. सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीच माया सारंगम. सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम्. सोदर्या प्रोक्तवार्ता विवसदशमुखादिष्टमारीच माया सारंगम. सारसाक्ष्या सपृहितमनुगतः प्रावधीर्वाणघातम्. Wow, excellent. That is Ramakrupa on you. Varshaji, we ended Sarangam with Makara. Yeah, Makara. Because that is not a continuation. Maya Sarangam and then Sarasaksha. सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीच माया सारंगम्. सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम्. Very good. तन्माया क्रन्दनिर्यापित भवदनुजां रावणस्था महर्षि. तेनार्तोऽपित्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात्. Wow. The neck got squeezed out of breath. Okay, go ahead. Yes. तन्माया क्रन्दनिर्यापित भवदनुजां रावणस्था महर्षि. तेनार्तोऽपित्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात्. Good, good, well done.
तन्मायाक्रन्द निर्यापित भवदनुजां रावणस्तामहर्षीत् तेनार्तोऽपित्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात्. So, Yes, go ahead. okay. सोदर्या प्रोक्तवार्ता विवसदसमुखा दिष्टमारीच माया सारङ्गं सारसाक्ष्या सपृहितमनुगतः प्रावधीर्वाणघातम् तन्मायाक्रन्तनिरयार्पितभवद्नुजां रावणस्तामहर्षिर्तेनार्तोऽपि त्वमन्तः किमपि मुदमध्यास्तद्वधोपायलाभात्. सोदर्या प्रोक्तवार्ता विवशदशमुखा दिष्टमारीच माया सारङ्गं सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् तन्मायाक्रन्द निर्यापित भवदनुजां रावणस्तामहर्षीत् तेनार्तोऽपित्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात्. गुरुजी का इंटरनेट चला गया शायद. Yeah, I think her internet is gone. Yeah. Network. Yeah, she said. I think she's trying to get in, but not possible. Huh? So what time is the consecration? It's at 12:20 India time when I checked last. 12:20? Yeah, it's from 12:20 to 12:45. India time. Yeah. Okay, India okay. time.
It says I'm host. Is that Lataji, shall I repeat this? okay? But yeah, repeat. Okay, And repeat. make my correction. सोदर्या प्रोक्तवाक्या विवसदसुमुखाधिष्टमारीच मायाः सारङ्गं सारसाक्ष्या सपृहितमनुगतः प्रावधीर्बाणघातम् तन्माया भवद्नुजां रावणस्ता महर्षि तेनार्तोऽपि त्वमन्तः किमपि मुदमथास् तद्वधोपायलाभात्. Hari Om, am I audible? Yes. Okay, I'm Yes. so sorry. My internet connection is getting less. Okay, but good, you were practicing throughout, right? Okay, now we have one more verse is remaining. I saw some hand that time. Okay, Sumana ji's hand I saw. And Padma Bhaskaran ji, you would like to? Oh, your son is also there today. Awesome. Okay. Sumana ji, Padma Bhaskaran ji, and Dhanush. Let's do the last verse. And so with so much difficulties, we are completing this. Okay. Bhuyasthanvi vichinvannanarhutadashamukhastvadvadhum madvadheneti. Bhuyasthanviyu. Varshaji, is it Bhuyasthanviyu or is we? That's all. Bhuyasthanvi Bhuyasthanviyu vichinvannahrita dashamukhastadvadhu dhum madvadhene. madvadheneti. Or madhvanetyuktva. There also you can stop. Iti uktva is the word. Madvadhenetyuktva. Bhuyasthanviyu vichinvannahrita dashamukhastadvadhu madvadhene tyuktva. Bhuyasthanvi vichinvannarhitadashamukhastvadvadhum madvadhenetyuktva. भूयस्तन्व्यो विचिन्वनहृत दशमुखस्त्वद्वद्धूम मध्वधेनेत्युक्त्वा. Okay, for you Dhanush, because it's little tough, I'll break it for you. You just repeat after me. Bhuyasthanvi Bhuyasthanvyum vichinvannarhita vichinvannarhita Chinvannarhita. vichinvannarhita Dashamukhastvadvadhum dashamukhastvadvantu vadhum dashamukhastvadvadhum vadhu wife. Dashamukhastvadvadhum. Tvad your. dashamukhastvadvadhum Vadhum. Madvadhenetyuktva. Madvadhena iti uktva. Madvadhena iti uktva. Madvadhenetyuktva. madvadhenetyuktva Padmaji, for you. Bhuyasthanvi vichinvannarhita dashamukhastvadvadhum madvadhenetyuktva.
इत्युक्त्वा भूयस्तन्व्यो विचिन्वनहृत दशमुखस्तद्वधूमध्वधेनेत्युक्त्वा वेरी गुड याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् याते जटायौ दिवमथ सुहृदः प्रातनो प्रेतकार्यम् धनुष याते जटायौ याते जटायो दिवमथ सुहृदः दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् प्रातनो प्रेतकार्यम् वेरी गुड गृह्णानन्तं कबन्धन् जगनिथ शबरी प्रेक्षपम्पातटे त्वम् गृह्णानन्तङ्कबन्धं जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वम् कृष्णानन्तङ्कबन्धं जगनिथ शबरीं प्रेक्ष्य पम्पातटे त्वम् धनुष गृह्णानन् तङ्कबन्धन् तङ्कबन्धन् जघनिथ शबरीं जघनिथ शबरीं प्रेक्षपम्पातटे त्वम् प्रेक्ष्य पम्पातटे त्वम् सम्प्राप्तो वातसूनु भृशमुदितमनाः पाहि वातालयेश सम्प्राप्तो वातसूनुं भृशुमुदितमनः पाहि पावातालयेश सम्प्राप्तो वातसूनुं भृशमुदितमनः पाहि वातालयेश धनुष सम्प्राप्तो वातसूनुम् सम्प्राप्तो वातसूनु भृशमुदितमनाः भृशमुदितमनाः पाहि वातालयेश पाहि वातालयेश गुड भूयस्तन्वी विचिन्वन्नर्तदशमुखस्त्वद्वधूं मद्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् भूयस्तन्वी विचिन्वन्नहृत दशमुखस्त्वद्वधूमद्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् भूयस्तन्व्यो भूयस्तन्वीं भूयस्तन्व्यो विचिन्वनः दशमुखस्तद्वधूमध्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनो प्रेतकार्यम् Try. विचिन्वन्नः दशमुखस्तद्वधूमध्वधेने याते जटायो दिवमथ प्रातनो प्रेतकार्यम् वेरी गुड गृह्णानन्तं कबन्धन् जघनिथ शबरीं प्रेक्षपम्पातटे त्वम् सम्प्राप्तो वातसूनुं भृशमुदितमनाः पाहि वातालयेश
गृह्णानन्तन् कबन्धं जघनिथ शबरीं प्रेक्ष्य पम्पाटतटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनः पाहि वातालयेश कृष्णानन्तं कबन्धं जगनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनः पाहि वातालयेश गृह्णानन्तं कबन्धं जघनितशबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनः पाहि वातालयेश. Wow, excellent, Dhanush. Well done. भूयस्तन्व्यो विचिन्वन्न हृत दशमुखस्तद्वधूं मद्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् गृह्णानन्तं कबन्धुं जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनः पाहि वातालयेश भूयस्तन्व्यो विचिन्वन्नहृतदशमुखस्तद्वद्वधूमद्वधेन युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् गृह्णानन्तं कबन्धं जगनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनः पाहि वातालयेश Bhrishamano, Bhrishamudita. सम्प्राप्तो वातसूनुं भृशमुदितमनः पाहि वातालयेश Very good. भूयस्तन्वीं विचिन्वन् नहृतदशमुखस्त्वदन् You should not say narhita, then it is arhita. Vichinvanna rita, chinvanna rita, chinvan arhita. विचिन्वन् नहृत. Arhita is the word, so you should not say narhita. Or vanna, chinvanna rita. You should not say chinvan, you should not say chinvan narhita. Chinvan arhita or chinvanna rita. चिन्वन्नहृत. भूयस्तन्वी विचिन्वन्नहृत दशमुखस्त्वद्वन्द्वधून्दमध्वधेने याते जटायो दिवमथ सुहृदः प्रातनो प्रेतकार्यम् गृह्णानन्तं कबन्धं जघनितशबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्ति वातसूनुं भृशमुदितमनः पाहि वातालयेश भूयस्तन्वी विचिन्वन्नहृतदशमुखस्त्वद्वधूमध्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् गृह्णानन्तं कबन्धं जगनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनः पाहि वातालयेश. Jai Shri Ram. May his kripa be with us. It was ambitious to do two things, but with one itself we have struggled. Doesn't matter. Next Monday we'll continue with 35 because we are still in the influence of the temple festivities that would go after Prana Pratishtha, because now they have reached only till Pampatata. Ramayana is not complete. Now Hanumanji, Sugriv and all have to come yet. So we have done one part of
Ramayana. Next Monday we'll continue with the other part, and then we'll go into our routine. Okay, let's end the session and we can join to the festivities in Ayodhya. Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om. Shri Ramachandrarpanamastu. Hari Om everyone. Jai Shri Ram. Jai Shri Ram. Hari Om. Thank you, Dr. Varsha. Jai Shri Ram. Thank you. Thank Jai you. Shri Ram. Jai Shri Ram. Jai Shri Ram. सदा सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद नारायण अखिल गुरु भगवन नमस्ते. Good. Yes. Thank you for doing it. For a minute we forgot it is Narayaniyam and it is not Ramji. Good. Thank you, my dear. Thank you. Hari Om, Thank you so everyone. much. Hari Om. Jai Shri Ram. Jai Shri Ram. Varsha ji. Hari Om.